जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत्समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 49 श्लोक नंबर 1। अथ एकोनपञ्चाशः सर्गः। ततः सकर्मणा तस्य विस्मितो भीमविक्रमः हनूमान् क्रोधतां रक्षोधिपमवैक्षत राजमानं महार्हेण काञ्चनेन विराजिता मुक्ता जालावृतेनाथ मुकुटेन महाद्युतिम् वज्रसंयोगसंयुक्तैर्महार्हमणिविग्रहैः हैमैराभरणैश्चित्रैर्मनसेव प्रकल्पितैः महारक्षौमसंवीतं रक्तचन्दनरोषितं स्वनुलिप्तं विचित्राभिर्विविधाभिश्च भक्तिभिः विचित्रं दर्शनीयैश्च रक्ताक्षैर्भीमदर्शनैः दीप्ततीक्ष्णमहादंश्रं प्रलम्बं दशनच्छदैः शिरोभिर्दशभिर्वीरो भ्राजमानं महोजसं नानाव्यालसमाकीर्णैश्शिखरैरिव मन्दरम् नीलाञ्जनचयप्रख्यं हारेणोरसिराजता पूर्णचन्द्राभवक्त्रेण सबालार्कमिवाम्बुदम् बाहुभिर्बद्धकेयूरैश्चन्दनोत्तमरोषितैः भ्राजमानाङ्गदैर्भीमैः पञ्चशीर्षैरिवोरगैः महति स्फाटिके चित्रे रत्नसंयोगचित्रिते उत्तमस्तरणास्तीर्णे सूपविष्टं वरासने अलङ्कृताभिरत्यर्थं प्रमदाभिः समन्ततः वालव्यजनहस्ताभिरारात्समुपसेवितम् दुर्धरेण प्रहस्तेन महापार्श्वेन रक्षसा मन्त्रिभिर्मन्त्रतत्त्वज्ञैर्निकुम्भेन च मन्त्रिणा उपोपविष्टं रक्षोभिश्चतुर्भिर्बलदर्पितं कृत्स्नं परिवृतं लोकं चतुर्भिरिव सागरैः मन्त्रिभिर्मन्त्रतत्त्वज्ञैरन्यैश्च शुभदर्शिभिः आश्वास्यमानं सचिवैः सुरैरिव सुरेश्वरम् अपश्यद्राक्षसपतिं हनूमानतितेजसं वेष्टितं मेरुशिखरे सतोऽयमिवतो यदम् सतैः सम्पीड्यमानोऽपि रक्षोभिर्भीमविक्रमैः विस्मयं परमं गत्वा रक्षोधिपमवैक्षत भ्राजमानं ततो दृष्ट्वा हनुमान् राक्षसेश्वरं मनसा चिन्तयामास तेजसा तस्य मोहितः अहो रूपमहो धैर्यमहो सत्त्वमहोद्युतिः अहो राक्षसराजस्य सर्वलक्षणयुक्तता यद्यधर्मो न बलवान् स्यादयं राक्षसेश्वरः स्यादयं सुरलोकस्य सशक्रस्यापि रक्षिता अस्य क्रूरैर्नृशंसैश्च कर्मभिर्लोककुत्सितैः सर्वे बिभ्यति खल्वस्माल्लोकाः सामरदानवाः अयं ह्युत्सहते क्रुद्धः कर्तुमेकार्णवं जगत् इति चिन्तां बहुविधामकरोन्मतिमान् कपिः दृष्ट्वा राक्षसराजस्य प्रभावममितौजसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे
एकोनपञ्चाशः सर्गः। जानकीकान्तस्मरणम्। जय जय राम राम।